श्रीगुरुभ्यो नमः। हरिः ओम्। कान्ताय कल्याणगुणैकधाम्ने नवद्युनाथप्रतिमप्रभाय नारायणायाखिलकारणाय श्रीप्राणनाथाय नमस्करोमि। अनाकुलं गोकुलमुल्ललास यत्पालितं नित्यमनाविलात्म तस्मै नमो नीरदनीलभासे कृष्णाय कृष्णारमणप्रियाय। अपि त्रिलोक्या बहिरुल्लसन्ति तमोहरन्ति मुहुरन्तरञ्च दिशादृशं नो विशदां जयन्ति मध्वस्य कीर्तिर्दिननाथदीप्तिम्। तमोनुदानन्दमवापलोकस्तत्त्वप्रदीपाकृतिगो गणेन यदास्य शीतां शुभुवा गुरुंस्तां त्रिविक्रमार्यान् प्रणमामि वर्यान्। मुकुन्दभक्त्यै गुरुभक्तिजायै सतां प्रसत्यै च निरन्तरायै गरीयसीं विश्वगुरोर्विशुद्धां वक्ष्यामि वायोरवतारलीलां। तां मन्त्रवर्णैरनुवर्णनीयां सर्वेन्द्रपूर्वैरपि वक्तुकामे संक्षिप्नुवाक्यै मयि मन्दबुद्धौ सन्तो गुणाढ्याः करुणां क्रियासुः। उच्चावचायेन समस्तचेष्टाः किं तत्र चित्रं चरितं निवेद्यं किन्तुत्तमश्लोकशिखामणीनां मनोविशुद्धै चरितानुवादः। मालाकृतस्तच्चरिताख्यरत्नैरसूक्ष्मदृष्टेः सुकुतूहलस्य पूर्वापरीकारमथा परं वा क्षाम्यन्तु मे हन्त मुहुर्महन्तः। श्रीवल्लभाज्ञां ससुरेन्द्रयाञ्चां सम्भाव्य तमां त्रिलोक्यां प्राणेश्वर प्राणिगणप्रणेता गुरुः सतां केसरिणो ग्रहेभूत्। ये गुणानाम जगत्प्रसिद्धाः यं तेषु स्मनि दर्शयन्ति साक्षान्महाभागवतः प्रबर्हं श्रीमन्तमेनं हनुमन्तमाहुः। कर्माणि कुर्वन् परमाद्भुतानि सभासु दैवीषु सभाजितानि सुग्रीवमित्रं स जगत्पवित्रं रमापतिं रामतनुं ददर्श। स्वानन्दहेतौ भजतां जनानां मग्नः सदा रामकथासुधायाम् असाविदानीं च निषेवमाणो रामं पतिं किं पुरुषे किलास्ते। तस्यैव वायोरवतारमेनं सन्तो द्वितीयं प्रवदन्ति भीमं स्पृष्टे वयं प्रीतिमता नीलेन नरेन्द्रकान्ता शुशुवेत्र कुन्ती। भुक्तं च जीर्णं परिपन्ति दत्तं विषं विषण्णो विषभृद्गणोतः प्रमाणकोटेः सहिहेलयागानेदं जगज्जीवनदेत्रचित्रम्। इन्दीवरश्रीजयसुन्दराभं स्मेराननेन्दुं दयितं मुकुन्दं स्वमातुलेयं कमलायताक्षं समभ्यनन्दः सुचिराय भीमः। अथैष वेषान्तरभस्मलीनः क्रमेण वायुप्रभवः सुतेजाः वृद्धाखिलाशं मुखरं प्रचण्डं भस्मीचकारा किल कीचकौघम्। पौत्रे पवित्राह्वयजामि पौत्रे धरामि धायासुरधीषु तापं कीर्तिं त्रिलोक्यां हृदये मुकुन्दं भेजे पदं स्वं सहजैः स भीमः। विष्णोः पदान्तं भजता नीलेन घोरप्रघातैरिति नाशितास्ते रसोजिताश्चञ्चलवृत्तयोलं शोभां न भेजुस्सुरवैरिमेघाः। अवैदिकं माध्यमकं निरस्तं निरीक्ष्य तत्पक्षसुपक्षपाती तमेव पक्षं प्रतिपादकोऽसौ न्यरूपन्मार्गमिहानुरूपं स्वसूत्रजातस्य विरुद्धभाषी तद्भाष्यकारोऽहम् इति ब्रुवन्यः। तं तत्क्षणाद्यो न दिदीक्षत स्म सौव्यासरूपो भगवान् क्षमाब्धिः। निगमसन्मणिदीपगणो भवत्तदरुवाग्गणपङ्कनिगूढभाः अविदुषामिति शङ्करताकरः स किल शङ्कर इत्यभिशुश्रुवे।
विश्वं मिथ्या विभुः अगुणवान् आत्मनां नास्ति भेदो दैत्याः इत्थं वदत गिरां दिक्षु भूय प्रसिद्धिम् आनन्दाद्यैः गुरुगुणगणैः पूरितो वासुदेवो मन्दं मन्दं मनसि दशतां हन्तनूनं तिरोभूत् इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीसुमध्वविजये महाकाव्यानन्दाङ्के दुर्वादिमतिर्व्याप्तिर्नाम प्रथमः सर्गः।